शिवे शृङ्गाराध्रां तदितरजने कुत्सनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजयिनी सखीषु स्मेराते मयि जननि दृष्टिः सकरुणा गते कर्णाभ्यर्णं गरुतयुव पक्ष्माणि दधति पुराम्भेतुश्चित्तप्रसमरसविद्रावणफले इमे नेत्रे गोत्राधरपति कुलोत्तं सकलिके तवा कर्णाकृष्टस्मरसरविलासं कलयतः विभक्तत्रैवर्ण्यं व्यतिकरतलीलाञ्जनतया विभाति त्वन्वेत्रत्रितयमिदमीसानदयिते पुनः स्रष्टुं देवान् द्रुहिणहरिरुद्रानुपरतान् रजः सत्त्वं बिभ्रत्तम इति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपराधीन हृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः नधः सोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि सम्भेदमनघम् निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्व्याहुः सन्तो धरणिधरराजन्यतनये त्वदुन्मेषाज्जातं जगदिदमशेषं प्रलयतः परित्रातुं संके परिहृतनिमेषास्तव दृशः तवापर्णे कर्णे जपनयनपैशून्यचकिता निलीयन्ते तो ये नियतमनिमेषाः सपरिकाः इयं च श्रीर्बद्धच्छदपुटकवाटं कुवलयं जहाति प्रत्यूषे निशि च विघटय्य प्रवसते तृषाद्राघी यस्य दरदलितनीलोत्पलरुचा दवीयां सुन्दीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यत वने वा हर्म्ये वा समकरनिपातो हिमकरः अराळं ते पाळियुगलमगरा राजन्यतनये न केशामाधत्ते कुसुमसरकोदण्डकुतुकम् तिरश्चीनो यत्र श्रवणपदमुल्लङ्घ्य विलसन् अपाङ्गव्यासङ्गो दिशति सरसन्धानधिषणम् स्फुरद्गण्डाभोगप्रतिफलित ताटङ्गयुगळम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथम् यमारुह्य द्रुह्यत्यवनिद्रत मर्केन्दुचरणं महावीरो मारः प्रमथपतये सज्जितवते सरस्वत्याः सूक्तिः अमृतलहरी कौसलहरीः पिबन्त्याः सर्वाणि श्रवणचुलुकाभ्यामविरलम् चमत्कारश्लाघ चलितशिरसः कुण्डलगणो झनत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते।